ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र स्त्रीप्रत्ययप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्माकं क्रमे तत्र 32तमः पाठः गतपाठः प्रवृत्तः। अस्मिन् 32तमे पाठे तत्र स्वाङ्गलक्षणं द्वितीयम् अस्माभिः पठितम्। अतत्स्थं तत्र दृष्टञ्च, तस्य उदाहरणं सुकेशी सुकेशा वार्थ्या इति पठितम्। तत्र सुकेश इति शब्दात् विकल्पेन ङीष् भवति। तदनन्तरं तत्र उक्तम् अप्राणिस्थस्यापि प्राणिनि दृष्टत्वात्, नाम तस्य स्वाङ्गत्वं भवति एवं रीत्या लक्षणकल्पनेन। तदनन्तरं तेन चेत् तत् तथा युतम् इति अग्रे उदाहरणम् अस्माभिः दृष्टम्। तत्र सुस्तनि सुस्तना वा प्रतिमा इति तत्र उदाहरणं दृष्टं। प्राणिवत् प्राणिसदृशे स्थितत्वात्, प्राणिवत् प्राणिसदृशे यत् स्थितं भवति तदपि स्वाङ्गं भवति, अतः तत्र ङीष् विकल्पः अवगन्तव्यः। ततः तत्र अग्रे अस्माभिः सूत्रं पठितं नासिकोदरौष्ठजङ्घादन्तकरणशृङ्गाच्च इति। तत्र नासिकादिभ्यः एभ्यः वा ङीष् स्यात् इति सूत्रस्य अर्थः दृष्टः। तत्र किमर्थमिदं सूत्रम् इति मूले एव उक्तं यत् आद्ययोः बह्वजलक्षणो निषेधः बाध्यते, नाम नासिका उदर न क्रोडादिबह्वचः इत्यनेन उक्तः निषेधः एतेन बाध्यते। पुरस्तादपवादन्यायात्, नाम पुरस्तादपवादन्यायेन इदं तत्र न क्रोडादिबह्वचः इत्यस्य एव बाधकः भवति, न तु सहनै विद्यमानपूर्वाच्च इत्यपि उक्तम्। अग्रे उक्तम् ओष्ठानां पञ्चानां तु असंयोगोपधातिति परिदासे प्राप्ते इदं वचनं, नाम इदं सूत्रं क्रियते मध्येपवादन्यायात्, नाम मध्येपवादाः पूर्वान् विधीन् बाधन्ते न तु उत्तरान् इति कृत्वा। तदनन्तरं तत्र सहनै विद्यमानपूर्वाच्च इति लक्षणस्तु प्रतिषेधः परत्वात् अस्य बाधकः भवति तेषु उदाहरणेषु इति सर्वम् अस्माभिः व्याख्यायां पठितं। तदनन्तरं तुङ्गनासिकी तुङ्गनासिका, ततः कुम्भोदरी कुम्भोदरा, बिम्बोष्ठी बिम्बोष्ठा, सुजङ्घी सुजङ्घा, शुभ्रदन्ती शुभ्रदन्ता, सुकर्णी सुकर्णा, सुशृङ्गी सुशृङ्गा इत्यादीनि सर्वाणि उदाहरणानि अत्र अस्माभिः चर्चितानि। ततः काशिकाकृतः अत्र वचनम् एकम् अस्माभिः पठितं। वृत्तिकृतः किं वचनम् अङ्गगात्रकण्ठेभ्यः वक्तव्यम् इति। अतः स्वङ्गी स्वङ्गा, सुगात्री सुगात्रा, सुकण्ठी सुकण्ठा इत्यादीनि रूपाणि अपि भवन्ति इति। तत्र केचन अत्र अनुक्तसमुच्चयार्थचकारेण इदं साधयन्ति, केचन तु इदम् अप्रामाणिकमेव वर्तते, नाम भाष्येन उक्तम् इति कृत्वा प्रमाणभूतं नास्ति इति कथयन्ति। अत्र सूत्रे क्रमशः यानि वार्तिकानि भवन्ति तानि अपि अस्माभिः पठितानि। पुच्छाच्च इति वार्तिकं पठितं, तस्य सुपुच्छी सुपुच्छा इति उदाहरणद्वयं पठितं। तदनन्तरं कबरमणिविषशरेभ्यो नित्यम् इति वार्तिकं पठितं। तत्र कबरं
चित्रं पुच्छं यस्याः सा कवरपुच्छी भवति। एवमेव मणिपुच्छी विषपुच्छी इत्यादीनि उदाहरणानि सर्वाणि अपि तत्र अस्माभिः साधितानि। ततः उपमानात् पक्षाच्च पुच्छाच्च इति अग्रिमं वार्तिकम् अस्माभिः पठितं। तस्मिन् वार्तिके तत्र उलूकपक्षीशाला इति पठितम्। उलूकपुच्छीसेना इति च। तदनन्तरं नक्रोडादिबह्वचः इति निषेधः पठितः। क्रोडादेः बह्वचश्च स्वाङ्गात् ङीष् न स्वाङ्गान् न ङीष् इति सूत्रस्य उदाहरणं दृष्टं सम्यक्। तदनन्तरं तत्र कल्याणक्रोडा इति उदाहरणं दृष्टं। क्रोडा अर्थात् अश्वानाम् उरः भवति इति पठितम्। आकृतिगणः अयं भवति, तस्मात् सुजघना इत्यादयः अपि प्रयोगाः सिद्ध्यन्ति इति उक्तम्। तदनन्तरं सहनै विद्यमानपूर्वाच्च इति सूत्रं पठितं। तत्र उक्तं सह इत्यादि तृकपूर्वान् ङीष् इति सूत्रस्य अर्थः उक्तः। अतः सकेशा अकेशा ततश्च विद्यमाननासिका इत्यादीनि उदाहरणानि तत्र पठितानि सम्यक्। तदनन्तरं तत्र अग्रिमं सूत्रम् अस्माभिः पठनीयं वर्तते। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। सकेशेति सः केशाः यस्याः इति बहुव्रीहिः सः केशो विद्यमानवचनः वोपसर्जनस्येति सभावविकल्पः स्वाङ्गाच्च इति प्राप्तस्य निषेधः नासिकोदर इति ङीष् विकल्पोऽप्यनेन बाध्यते इत्युक्तं स्मारयितुमुदाहरति विद्यमाननासिकेति। विद्यमाना नासिका यस्याः इति बहुव्रीहिः सम्यक् इति तत्र लिखितम् इति व्याख्यायाम् अस्माभिः अन्ते इमाः पङ्क्तयः पठिताः। अयं 32 पाठः स्त्रीप्रत्ययप्रकरणस्यास्य प्रवृत्तः। अधुना तावत् स्त्रीप्रत्ययप्रकरणस्यास्य 33 पाठः अस्माकं क्रमे अग्रे आरब्धो भवति। तत्र 33 अस्मिन् पाठे अग्रिमं सूत्रम् अस्माभिः पठनीयं वर्तते। तच्च सूत्रं भवति एवम्। नखमुखात् संज्ञायाम् इत्यस्ति। एवं खलु। तत्र नखमुखात् नखञ्च मुखञ्च नखमुखं तस्मात् नखमुखात् समाहारद्वन्द्वः भवति अत्र। ततः संज्ञायाम् इति सप्तम्यन्तं भवति इत्युक्तमेव। व्याख्याता कथयति नखमुखादिति समाहारद्वन्द्वः शेषपूर्णेन सूत्रं व्याचष्टे ङीष्णेति। अत्र अन्यतो ङीष् इत्यतः ङीष् इत्यनुवर्तते। स्वाङ्गाच्चोपसर्जनादसंयोगोपधात् इत्यतः स्वाङ्गात् नक्रोडादिबह्वचः इत्यतः च न इति। अपि च स्त्रियां प्रातिपदिकात् प्रत्ययः परश्च इति एते अन्ये अधिकाराः अत्र अनुवर्तन्ते। ततः सूत्रार्थः उच्यते। मूले सूत्रार्थः तदेव शेषपूर्णेन सूत्रार्थं कथयन्नस्ति इति कथयति खलु व्याख्याता। मूले किमुक्तं ङीष् न स्यात् इति व्याख्याता कथयति स्वाङ्गाच्च इति प्राप्तस्य निषेधोऽयं स्वाङ्गाच्चोपसर्जनादसंयोगोपधात् इति योऽयं निषेधः इति यः विधिः तस्य निषेधः एषः भवति। एवं खलु। नाम तद् स्वाङ्गवाचकः नखशब्दः मुखवाचकः च यः मुख इति च स्वाङ्गवाचकः यः शब्दः तदन्तेभ्यः प्रातिपदिकेभ्यः स्त्रीत्वविवक्षायां ङीष् न भवति अपितु टावेव भवति इति भावः इति। तत्र
नखान्तमुदाहरति शूर्पणखेति एवं खलु कथयति राक्षसी विशेषस्य नाम इति रावणस्य स्वसा आसीत् खलु रामायणे प्रसिद्धखलनायिका खला चैषा नायिका खलनायिका एवं खलु तत्र अग्रे कथयति शूर्पाणि इव कररुहाः यस्याः कररुहाः नाम तदेव नखाः इति अश्वपदविग्रहो भवति नाम स्वपदविग्रहः अश्वपदविग्रहः इत्येतस्मिन् विषये अग्रे ज्ञास्यते समासप्रकरणे कथयति संज्ञात्वेन नित्यसमासत्वात् इति एवं खलु नाम संज्ञायां समासः नित्यः भवति कुतः वाक्यत्वेन नाम न व्यवह्रियते वाक्यत्वेन संज्ञा न व्यवह्रियते संज्ञा तु समस्तपदत्वेन एव व्यवह्रियते यदि समासः अस्ति अन्यथा असमस्त अखण्डपदयुक्ताः अपि संज्ञाः भवन्त्येव सम्यक् अग्रे कथयति पूर्वपदात् संज्ञायाम् इति नत्वम् अट्कुवाङ्मं व्यवायेपि इत्यनेन णत्वं न प्राप्नोति कुतः समानपदत्वाभावात् अखण्डपदत्वाभावात् तच्च सूत्रं पूर्वमस्माभिः पठितमेव अतः एतेन णत्वं भवति अतः शूर्पणख इत्यस्मात् टापि सति शूर्पणखा इति रूपं सिद्धं भवति अग्रे कथयति व्याख्याता केवलयौगिकत्वे तु ङीष् भवत्येव णत्वं तु न इति केवलयौगिकत्वे तु ङीष् भवत्येव किमुक्तं नखमुखात् संज्ञायाम् नाम प्रकृते यौगिकः यदि केवलः शब्दः वर्तते नाम संज्ञा यदि गम्यमाना नास्ति एवं खलु यौगिकत्वं वर्तते शूर्प इव नखाः इति यदि उच्यते संज्ञा न विवक्ष्यते यदि तदा ङीष् अपि भवति तदा ङीष् तु भवत्येव णत्वं तु न भवति कुतः भिन्नपदस्थत्वात् ततः शूर्पनखी इति तदा वक्तव्यम् इति भावः असंज्ञायाम् इति भावः यौगिकत्वं नाम केवलयौगिकत्वं नाम संज्ञाभावः असंज्ञायाम् इति भावः अयं ङीषः निषेधः णत्वं च एतद्द्वयमपि संज्ञाश्रितं वर्तते यतोहि नखमुखात् संज्ञायाम् इत्यत्रापि संज्ञायाम् इत्युक्तम् अपि च पूर्वपदात् संज्ञायामगः इत्यत्रापि णत्वविधायकसूत्रे अपि संज्ञायाम् इत्युक्तम् इति भावः एवं खलु अग्रे कथयति गौरमुखा मुखान्तस्य उदाहरति कथयति कस्याश्चिन्नाम एवं खलु इदं कस्याश्चित् नाम भवति गौरं मुखं यस्याः सा गौरमुखा भवति सम्यक् अतः तत्र तदेव मुखान्तत्वं वर्तते इति कृत्वा मुखान्तत्वात् प्रकृते टाप् भवति गौरमुखा गौरमुखं यस्याः सम्यक् अतः गौरमुखशब्दात् टाप् इति गौरमुखा इति उच्यते अन्यानि अपि एवं रीत्या नखमुखात् संज्ञा नाम नखान्तानि मुखान्तानि च उदाहरणानि द्रष्टुं शक्यन्ते यदि संज्ञात्वेन क्वचित् व्यवह्रियमाणानि वर्तन्ते इति भावः व्याख्याता कथयति श्वेतं मुखं यस्याः इति अश्वपदविग्रहः कस्य गौरमुख इत्यस्य नाम संज्ञा अस्ति अतः विग्रहः न युज्यते तथापि अश्वपदविग्रहः अत्र कथञ्चित् कल्पनीयः विग्रहस्थस्वकीयानि वाक्यानि समस्ते पदे अपि यथावत् व्यवह्रियन्ते अथवा प्रयुज्यन्ते सः स्वपदविग्रहः उच्यते यत्र विग्रहस्थपदानि समस्ते पदे नोपयुज्यन्ते सः अश्वपदविग्रहः इत्युच्यते इति भावः
राजपुरुषः अत्र राज्ञः पुरुषः विग्रह तद् राजन्नस् पुरुषसु राज्ञः पुरुषः इति विग्रहः क्रियते तर्हि विग्रहे श्रूयमाणानि पदानि समासे अपि श्रूयन्ते। अधिगोपम् अथवा अधिहरि अत्र अलौकिकविग्रहः भवति हरौ इति एवं खलु। परन्तु नाम विग्रहः तत्र नाम हरौ इति हरि ङि इति अलौकिकविग्रहः भवति, हरौ इति लौकिकविग्रहः भवति। अलौकिकविग्रहः नैव, हरौ इति अलौकिकविग्रहः भवति, अलौकिकविग्रहः भवति अधिहरि ङि एवं खलु। अतः प्रकृते समस्तलौकिकविग्रहवेलायां प्रयुक्तानि पदानि सर्वाणि अपि तदेव प्रकृते समस्तपदे यथावन्न श्रूयन्ते, अतः अस्वपदविग्रहः भवति। तदिदं विस्तरेण समासप्रकरणे पठिष्यते इत्युक्तमेव, तथापि ईषदिव अत्र उक्तं किञ्चिदिव भवतु। तत्र मूले एव आगमिष्यन्ति विग्रहः द्विधा, लौकिकः अलौकिकश्च। अग्रे कथयति ताम्रमुखी इति मूले उच्यते, संज्ञायां किं ताम्रमुखी कन्या इति एवं खलु। व्याख्यातः यौगिकोऽयम् इति, नाम अयं यौगिकः वर्तते इति भावः वा न वा। तत्र यौगिकः नाम तदेव, नाम प्रकृतिप्रत्ययोः प्रकृतिप्रत्यययोगलभ्यार्थवाचकः यः भवति सः यौगिकः इति भवति एवं खलु। अत्र तु तथा नास्ति, नाम संज्ञायां गम्यमानायां, संज्ञाशब्दस्तु तत्र तस्य विग्रहः यः भवति सः विग्रहः एव न भवति वस्तुतः। प्रकृतिप्रत्ययविभागः तत्र समस्तपदं यदि अस्ति तर्हि विग्रहं कृत्वा विग्रहेपि तस्य प्रकृतिप्रत्ययविभागः दर्शनीयः इति न भवति। पूर्वोत्तरपदयोः प्रकृतिप्रत्ययविभागः दर्शनीयः इति न भवति एवं खलु। अतः ताम्रमुखी कन्या अयं यौगिकः वर्तते। अत्र ताम्रं मुखं यस्याः इति विग्रहः क्रियते इति, नाम एषा संज्ञा नास्ति। असंज्ञात्वं प्रकृते यौगिकपदवाच्यं विवक्षितं वर्तते व्याख्यातुः, अतः सः एवं पुनः पुनः वदन्नस्ति। सम्यक्। ततः अत्र संज्ञा नास्ति, अतः ङीषः निषेधोऽपि न भवति, ताम्रमुखी इति भवति। स्वाङ्गाचोपसर्जनादसंयोगोपधात् इत्यनेन ङीष् भवति इति भावः। विकल्पेन भवति इति कृत्वा ताम्रमुखा इत्यपि पक्षे रूपं भवति इति भावः एवं खलु। ततः अस्मिन् सूत्रे एतावानेव विशेषः अत्र वर्तते। अधुना अग्रिमं सूत्रम् अत्र पश्यामः। अग्रे सूत्रं भवति दिक्पूर्वपदानीप् इति। सम्यक्। तत्र दिक्पूर्वपदात् इति एकं पदं भवति, पञ्चम्यन्तं, पञ्चमे विभक्तेः एकवचनान्तं भवति। ङीप् इति प्रथमान्तं भवति। तत्र दिक्पूर्वपदात् इत्यस्य विग्रहं स्वयमेव प्रस्तौति व्याख्यामूले कथयति दिक्पूर्वपदं यस्य तद्दिक्पूर्वपदम् एवं खलु। तस्मात् दिक्पूर्वपदात् बहुव्रीहिः भवति। स्वाङ्गात् इत्यनुवर्तते एवं खलु। स्वाङ्गाचोपसर्जनादसंयोगोपधात् इत्येतस्मात्। प्रातिपदिकादिति नाम ज्ञाप्रातिपदिकात् इत्यतः। प्रत्ययः परश्च स्त्रियाम् एतेपि अधिकाराः अवगन्तव्याः। ततः कथयति अन्यतो ङीष् इत्यतः ङीष् इत्यनुवृत्तं षष्ठ्या विपरिणम्यते इति, नाम ङीषः एवं रीत्या विपरिणम्यते। तदाह दिक्पूर्वेत्यादिना इति मूले सूत्रार्थः द्रष्टव्यः। दिक्पूर्वपदात् स्वाङ्गान्तात् प्रातिपदिकात् परस्य ङीषो ङीबादेशः स्यात् इति एवं खलु।
वनम दिक्पूर्वपदात् स्वाङ्गान्तात् प्रातिपदिकात् परस्य नाम तादृशात् प्रातिपदिकात् परस्य ङीषः ङीप् आदेशः भवति। वस्तुतः तत्र आदौ ङीष् तदनन्तरं तस्य ङीप् इति आदेशः इत्येतस्मिन् कथने किं स्वारस्यम् इति कदाचित् व्याख्याता चर्चां करिष्यति। यद्यपि प्रकृते पित्स्वरः अपेक्षितः एतदर्थं ङीप् इति विहितः इति वक्तुं उचितं कदाचित् भवेत्, परन्तु ङीषः ङीप् इति आदेशः कुतः, एतादृशकथने किं प्रयोजनम् इति पश्यामः। उदाहरणमादौ पश्यामः। प्राङ्मुखीति तत्र उच्यते, प्राग्मुखं यस्याः इति विग्रहः उच्यते। मानवः प्राग् नाम प्राची दिग् विशेषः। कथयति ङीषो ङीप् विधेः फलमाः। ङीषः ङीप् विधिः अत्र विधीयमानः वर्तते, तस्य फलं किम् अस्ति, तस्य प्रयोजनं किम् अस्ति इति चेत् फलमाह किमाह आद्युदात्तं पदमिति मूले कथयति। आद्युदात्तं पदं व्याख्याता कथयति ङीपः पित्वात् अनुदात्तत्वे बहुव्रीहि प्रकृतिस्वरेण आद्युदात्तत्वं, बहुव्रीहि प्रकृतिस्वरेण आद्युदात्तत्वम् अत्र भवति इति भावः। सः अपेक्षितः उदाहरणेषु। कथयति ङीषि तु प्रत्ययस्वरेण अन्तोदात्तत्वं स्यादित्यर्थः इति। एवं खलु ङीष् यदि विधीयेत तर्हि तद् प्रत्ययस्वरेण अन्तोदात्तत्वं स्यात्, तन्नापेक्षितम्। कथयति न च स्वतन्त्रः ङीबेव विधीयताम् इति वाच्यं, तर्हि नाम पित्वात् अनुदात्तत्वे बहुव्रीहि प्रकृतिस्वरेण आद्युदात्तत्वं भवति इति उच्यते खलु, तर्हि साक्षात् ङीपेव उच्यताम्, स्वतन्त्रः ङीपेव उच्यताम्। ङीष् आदौ विधीयते, तस्य स्थाने ङीप् इति विधीयते, तथा कुतः साक्षात् ङीप् एव विधातुं न शक्यो वा इति चेत् तथा न वक्तव्यं। कुतः कथयति तथा सति प्राग्गुल्फा इत्यादावपि असंयोगोपदहात् इति निषेधं बाधित्वा ङीप् स्यात्, ङीप् प्रसङ्गात् इति। एवं खलु प्राग्गुल्फा इति वर्तते, तत्र असंयोगोपदहात् इति निषेधः उक्तः खलु। एवं खलु इति निषेधं बाधित्वा ङीप् प्रसङ्गात्, नाम तत्र असंयोगोपदहात् इत्यस्य तत्र इति निषेधं बाधित्वा ङीप् प्रसङ्गात्, नाम अत्र साक्षात् ङीपः प्रवृत्तिः स्यात् इति। यदि तु ङीषः ङीबादेशविधिः क्रियते तदा तु किमुच्यते, तदेव कथयति ङीषः ङीबादेशविधौ तु स्वाङ्गाचोपसर्जनात् इति विहितङीषः ङीप् विधानान्न दोषः इति। असंयोगोपदहात् इत्यनुवृत्त्यङ्गीकारे तु प्रतिपत्तिगौरवम् इति भावः। तत्र पश्यन्तु, सुगुल्फा इत्यत्र असंयोगोपदहात् इत्युक्तं खलु। यदि ङीषेव न प्राप्तः स्यात् तर्हि तस्य स्थाने ङीप् अपि न भविष्यति। आदौ ङीष् विधेयः, तस्य स्थाने ङीप् विधेयः इति यदि प्रतिबन्धं कुर्मः तर्हि ङीषेव न प्राप्तः भवति सुगुल्फ इति शब्दात्। कुतः तस्य संयोगोपधत्वं वर्तते, असंयोगोपधत्वात् तत्र निषेधः प्रवर्तते। ङीषेव न भवति तर्हि ङीप् कस्य स्थाने कर्तव्यः। अतः प्रकृते सुगुल्फा इत्यादिषु साक्षात् ङीषः बाधः ङीपा न क्रियेत, तदर्थं ङीषः स्थाने ङीप् वक्तव्यः, न तु साक्षात् ङीप् वक्तव्यः इति भावः। अन्यथा सुगुल्फ इत्यादिषु अपि ङीषः बाधं कृत्वा ङीप् प्रसक्तः स्यात्, अनिष्टं च रूपं लभ्येत इति भावः। एवं खलु विहितङीषः ङीविधानां न दोषः इत्युक्तं खलु। अग्रे
अग्रे कथयति असंयोगोपधात् इति अनुवृत्त्यङ्गीकारे तु प्रतिपत्तिगौरवम् इति भावः। असंयोगोपधात् इति अनुवृत्तेः अत्र सम्बन्धं कथयेम तर्हि प्रतिपत्तिगौरवं नाम तत्र निश्चयेन गौरवं भविष्यति इति भावः। अतः तदपेक्षया ङीषः स्थाने ङीप् इत्येव उच्यतां सर्वविधापि मर्यादा भविष्यति इति भावः। प्रतिपत्तिः इति प्रवृत्तिः इत्यस्यापि नामान्तरं भवति इति एतावान् विशेषः अस्मिन् सूत्रे भवति दिक्पूर्वदान् ङीप् इत्यत्र। अधुना अग्रिमं सूत्रं पठ्यते। तच्च वर्तते एवं वाहः इत्यस्ति। वाहः इत्येतस्मिन् सूत्रे तत्र एकमेव पदं भवति, पञ्चमी विभक्तेः एकवचनान्तञ्च इदं भवति। वाहः वाह् इति शब्दस्य पञ्चम्यन्तं भवति। सम्यक्। तत्र प्रकृते किं किम् अनुवर्तते इति द्रष्टव्यं। प्रातिपदिकात् प्रत्ययः परश्च अनुपसर्जनात् स्त्रियाम् एते अधिकाराः लभ्यन्ते। अन्यतो ङीष् इत्यतः ङीष् इति दीर्घजिह्वी छन्दसि इत्यतः छन्दसि इत्यनुवर्तते इति चिन्तयामः, पश्यामः अग्रे व्याख्याता किं कथयति पश्यामः। वाह् इति पञ्चम्यन्तं प्रातिपदिकात् इति अनुवृत्तस्य विशेषणं तदन्तविधिः एवं खलु वा न वा? ततः अग्रे कथयति तदाह वाहन्तादिति नाम सूत्रार्थः द्रष्टव्यः। वाहन्तात् प्रातिपदिकात् ङीष् स्यात् एवं खलु ङीष् स्यात् इत्युच्यते। उदाहरणं तु अग्रे द्रष्टव्यं वर्तते। दित्यौहि इति उदाहरणं साधयिष्यते। कथयति ङीषेवानुवर्तते इति मूले उक्तं खलु। ङीष एव अनुवर्तते न ङीप् व्याख्याता इति अन्यतो ङीष् इत्यतः इति शेषः न ङीप् इति दिक्पूर्वदान् ङीप् इति पूर्वसूत्रे सन्निहितमपि ङीप् ग्रहणमत्र नानुवर्तते अस्वरितत्वादित्यर्थः। स्वरे विशेषः तत्र स्वरितत्वं नास्ति ङीप् इति पदे येन तस्य अत्र अनुवर्तनं भवेत्। स्वरितत्वासरितत्वं च गुरुशिष्यपरम्परयैव अस्माभिः एतावता रक्षिता वर्तते इति भावः लक्ष्यानुरोधेन। सम्यक्। अतः यद्यपि द्वयोः अपि इ इत्येव अवशिष्यते परन्तु अनुबन्धभेदकारणात् स्वरभेदोऽपि भवति इति भावः। अतः एव उक्तं स्वरे विशेषः इति। समीचीनं। तदनन्तरम् अग्रे वर्तते दित्यौहि इति नाम उदाहरणं प्रस्तुतं वर्तते। मूले अस्ति खलु दिव्यवाट् च मे दित्यौहि च मे एवं खलु। तत्र कथयति दित्यौहि इति अस्य अर्थविषये कथयति। गवां तावत् षण्मासात्मकं एकैकं वयः एवं खलु। गर्भाश्च मे वत्साश्च मे इत्यनुवाके नाम वेदे अनुवाकाः भवन्ति खलु। अनुक्रान्तानि वयांसि तत्र वयांसि उक्तानि सन्ति अथवा अनुक्रान्तानि वर्तन्ते एवं किल। कथयति तत्र तृतीयं वयः दित्यशब्देन उच्यते इति एवं खलु। तृतीयं वयः यद्भवति तृतीयम् आयुषः घट्टविशेषः तृतीयः दित्यशब्देन व्यवह्रियते इति यजुर्वेदभाष्ये भवस्वामी धूर्तस्वाम्यादि कृतकल्पभाष्येषु च स्पष्टम् एवं रीत्या केचन भाष्यकाराः अपि अत्र एवम् अर्थं कुर्वन्ति इति भावः। सम्यक्। तर्हि रूपम् अस्माभिः साधनीयं वर्तते दित्यौहि
अपि च तत्र एवं दित्यौहि नाम एतावता वेदे दित्यशब्दस्य कः अर्थः उक्तः वर्तते सः अर्थः उक्तः सम्यक्। तृतीयं वयः, वयसः भेदविशेषः इति भावः। ततः इदानीं तत्र दित्यौहि इत्यस्य रूपसिद्धिम् अधुना कथयितुम् आरभते। कथयति दित्यं वहति इति विग्रहे छन्दसि सहः वहश्च इति णिः, नाम दित्य इति उपपदे सति वह इति धातोः णि प्रत्ययः भवति। एवं खलु? एतत् सूत्रद्वयसहकारेण छन्दसि सहः वहश्च का स्थितिः जाता तर्हि दित्य अं वह णि णि इत्यस्य तत्र सर्वलोपः भवति, उपधा वृद्धिः। अत उपधायाः इत्यनेन वकारोत्तरवर्तीयः अकारः भवति तस्य आ इति भवति। अतः दित्य सुबोधः तु प्रातिपदिकः इत्यनेन सुब्लोपः अपि सुब्लुक् अपि अवगन्तव्यः। दित्य वाह् इति णि इत्यस्य तु सर्वलोपः भवति। उपपदसमासः भवति केन? उपपदमतिं तद् समासेषु अग्रे पठिष्यते। कथयति दित्यवाह शब्दात् ङीष् इति। दित्यवाह इति यः शब्दः तस्मात् ङीष् प्रत्ययः भवति। दित्यवाह् इति भवति सम्यक्। तदनन्तरं कथयति वाह ऊठ् एतेन व इत्यस्य ऊठ् इति सम्प्रसारणं भवति। का स्थितिः जायते? दित्य उ आह् ई सम्प्रसारणाच्चैतन्येन पूर्वरूपमपि अत्र स्मर्तव्यं। दित्य ऊह् ई एवं खलु? एत्येधत्यूट्सु गुणः प्राप्तः, परन्तु पठितेन सूत्रेण एत्येधत्यूट्सु इत्यनेन वृद्धिः भवति। दित्यौहि इति तत्र रूपं भवति। दित्यौहि तदनन्तरं सुप्रत्ययः आयाति, तस्य सोर्लोपः भवति। दित्यौहि इति रूपं तत्र सिद्धं भवति। एवं खलु? ततः अग्रे कथयति णिप्रत्ययस्य छन्दोमात्रविषयत्वात् एतत् अवाक्यम् उदाहृतम् इति। णिप्रत्ययः वेदे एव भवति, छन्दसि एव भवति। अतः किं कथयति? णिप्रत्ययस्य छन्दोमात्रविषयत्वात् एतत् न वेदवाक्यम् उदाहृतं, नाम वेदवाक्यमेव उदाहरणत्वेन स्वीकृतमिति भावः। दित्यवाट् च मे दित्यौहि च मे इति यजुर्वेदे आयाति खलु। अग्रे कथयति लोके तु वाहयतेः क्विपी, न लोके तर्हि वैदिकमिदं सूत्रं, तर्हि वैदिकप्रकरणं तु एतेन ग्रन्थकर्त्रा पृथक् कृतं वर्तते खलु, तत्रैव कुतः न पठ्यते इति चेत् लोके अपि भवति। तद् व्याख्यात्र उच्यते, मूले तु नोक्तं। किं कथयति? लोके तु वाहयतेः क्विपी वाहशब्दात् ङीषि दित्यौहि इति रूपम् इति भावः। लोकेपि सम्भवति इति एषः कथयति। अग्रे कथयति वैदिकप्रक्रियायाम् उपन्यसनीयमेतत् सूत्रं, नाम उपन्यसनीयम् एतत् सूत्रम् एतदर्थम् इहोपन्यस्तं, नाम लौकिकमपि इदम् उदाहरणं सम्भवति, तदर्थम् अत्र उपन्यस्तम् इति भावः। इति एतत् सूत्रगतः कश्चन विशेषो भवति। समीचीनं। ततः अग्रे सूत्रम् अत्र भवति सख्यशिश्वीति भाषायाम् इत्यस्ति। तत्र सखी इति प्रथमं पदं भवति, अशिश्वी इति द्वितीयं पदं भवति, प्रथमान्तं। प्रथमं सखी इत्यपि प्रथमान्तम्। इति अव्ययं भवति।
भाषायाम् इति सप्तम्यन्तं भवति। सखी शिश्वी सखी अशिश्वी इति भाषायां चत्वारि पदानि अस्मिन् सूत्रे भवन्ति। प्रकृते ज्ञाप्रातिपदिकात् इत्यस्मात् प्रातिपदिकात् प्रत्ययः परश्च स्त्रियाम् इत्येते अन्ये च अधिकाराः अत्र अनुवर्तन्ते। अन्यतो ङीष् इत्यस्मात् च सूत्रात् ङीष् इत्यनुवर्तते। सम्यक्। अतः अग्रे सूत्रार्थः उच्यते। सखिशब्दात् अशिशुशब्दात् च ङीष् निपात्यते भाषायाम्। एवं खलु। ङीष् इति प्रत्ययः अत्र निपातितः भवति भाषायां, नाम लौकिकभाषा या प्रयुज्यते तदेव कथयति। लौकिकप्रयोगो भाषा, नाम लोके ये प्रयोगाः, लोके ये संस्कृतप्रयोगाः व्यवह्रियन्ते सा भाषा इति शब्देन ते प्रयोगाः भाषा इति शब्देन व्यवह्रियन्ते। एवं खलु। कथयति तर्हि वेदे नैव स्यादित्यतः इति शब्दः इति मूले उक्तं खलु। इति शब्दः प्रकारे भाषायाम् इत्यस्य अनन्तरं द्रष्टव्यः। प्रकारे इत्यनन्तरं वर्तते इति शेषः। मूले इति शब्दः प्रकारे वर्तते भाषायाम् इत्यनन्तरं द्रष्टव्यः। प्रकारः सजातीयता इति। प्रकारवचने थाल् इत्यादिषु अग्रे प्रकारवचनं नाम सजातीयत्वं, तत्र जातीयत्वं विवक्षितं भवति, तद् अग्रे वक्ष्यते। एवं खलु। समानजातीयत्वं सजातीयतया इति तत्र विवक्षितं भवति। तर्हि नैव अत्र नाम तद् लौकिकप्रयोगार्थे सखीशब्दः अशिश्वी शब्दः इति एतत् शब्दद्वयं ङीषन्तत्वेन निपात्यते इति भावः। सम्यक्। एवं खलु। कथयति सः च इति शब्दः भाषायाम् इत्यस्य अनन्तरं सन्निवेश्यते इत्यर्थः। इति शब्दः प्रकारे वर्तते, भाषायाम् एतदनन्तरं निवेश्यते सूत्रे इति भावः। सखी अशिश्वी भाषायाम् इति। परन्तु पक्षः कः, नाम शङ्का कुतः आरब्धः, व्याख्यात्र तत्र अवतरणिका कुतः आरब्धा इति चेत् आदौ तु उक्तवान् सखिशब्दात् अशिशुशब्दात् च स्त्रियां ङीष् निपात्यते भाषायां। लौकिकप्रयोगो भाषा। तर्हि वेदे नैव स्यात्, नाम वेदे न स्यात् इति। एवं खलु। नाम वेदे अपि भवति इति एतदर्थम् इति शब्दः प्रयुक्तः इति भाति इति विवक्षा। अस्तु। अग्रे कथयति सः च इति शब्दः भाषायाम् इत्यनन्तरं निवेश्यते इत्यर्थः। अस्तु। ततः भाषायां वेदे चेति फलितम्। एवं पश्यन्तु। इति शब्देन वेदोऽपि गृहीतः इति भावः। इति विशिष्टेन व्याख्यानेन इदं साध्यते प्रकृते। एवं खलु। भाषायां वेदे च कथयति नन्वेवं सति भाषायामिति व्यर्थम् इत्यत आह तेनेति। तेन छन्दस्यपि क्वचित्, नाम भाषाग्रहणेन भाषायां तु सर्वत्र भवति, वेदे तु क्वचिदेव लभ्यते इति भावः। क्वचिदिति लभ्यते, वेदे क्वचित् भवति इति भावः। भाषायां तु सर्वत्र अयं ङीष् वक्तव्यः एव, वेदे क्वचित्। कथयति सखी इति उदाहरणं कथयति। सखीशब्दात् ङीषि यस्येति च इति खकारात् इकारस्य लोपः। एवं खलु। सखी ई लोपः, सख ई सखी इति सिद्ध्यति। अग्रे कथयति भाषायां किं सखा सप्तपदा भव इति। नाम क्वचित् वेदे तत्र सखा सप्तपदा इत्यपि श्रूयते इति भावः। मूले उक्तं खलु। अनैव तद् व्याख्यात्र एव, प्रत्युदाहरणं व्याख्यात्र एव प्रतिपाद्यमानं वर्तते। अग्रे अशिश्वी इति।
व्याख्याता कथयति न विद्यते शिशुः यस्याः इति विग्रहः अशिशुशब्दात् ङीषि उकारस्य यण् एवं खलु अशिशु इ यण् भवति अशिश्वी इति सिद्ध्यति कथयति अशिश्वी शिशुना विना इत्यमरः अशिश्वी शिशुना विना अग्रे कथयति छन्दस्यपि क्वचित् इत्यस्य उदाहरणमाह आधेनवो धुनयन्तां तत्र मूले उक्तं खलु आधेनवो धुनयन्ताम् अशिश्वीः कथयति अशिश्वी शब्दात् जसि दीर्घात् जसि च इति पूर्वसवर्णदीर्घनिषेधाभावश्छान्दसः इति क्व अशिश्वी शब्दात् जसि नाम जस् प्रत्ययः भवति दीर्घात् जसि इति पूर्वसवर्णदीर्घनिषेधाभावः पूर्वसवर्णदीर्घनिषेध अभावः नाम पूर्वसवर्णदीर्घो न भवति इति निषेधस्य अभावः केन दीर्घात् जसि च इत्यनेन निषेधः खलु उच्यते बहुवचने मानवः नाम जस् अस्ति अत्र वस्तुतः जसि परतः वयं तु गौर्यः नद्यः इति साधयेम तर्हि कथमत्र अशिश्व्यः इति न अशिश्वीः इति उच्यते इति चेत् दीर्घात् जसि च इति निषेधः भावः नाम पूर्वसवर्णदीर्घस्य यः निषेधः न दृश्यते प्रथमा बहुवचने अशिश्वीः इत्यत्र सः छान्दसः छान्दसत्वात् तस्य निर्वाहः क्रियते एवं खलु अतः अत्र तदेव अयमेव विशेषः इति शब्दपाठसामर्थ्यात् तत्र व्याख्यानं क्रियते वेदे अपि लोके अपि वेदे तु क्वचिदेव इति अर्थः वेदे लभ्यते सम्यक् अतः एव सखा इत्यादीनि अपि रूपाणि दृश्यन्ते इति भावः अत एव च मूले उक्तं छन्दसि अपि क्वचित् इति एवं खलु इति एतावान् कश्चन विशेषः अस्मिन् सूत्रे भवति अधुना तावत् अग्रे अत्र सूत्रम् अस्ति तत्पठनीयं सूत्रं व्याख्याता इङ्गितं करोति जातेरस्त्री मूले उक्तं जातेरस्त्रीविषयादयोपधात् इति इत्यस्ति तत्र एतत् सूत्रपठनसमये नाम पठ्यमानमेव अस्ति परन्तु अग्रे विशेषेण अस्माभिः जातिः नाम का व्याकरणशास्त्रे जातिः नाम का ग्राह्या इत्येतस्मिन् विषये विस्तरेण अत्र चर्चा भविष्यति तत्र जातेः इति प्रथमं पदं पञ्चम्यन्तं भवति अस्त्रीविषयात् इति पञ्चम्यन्तं भवति नाम पञ्चमे विभक्तेः एकवचनान्तं भवति अयोपधात् इत्यपि पञ्चम्यन्तं भवति जातेः स्त्रीविषयात् अयो त्रीणि अपि पदानि प्रकृते पञ्चम्यन्तानि भवन्ति तत्र स्त्रीविषयात् स्त्रिया विषयः स्त्रीविषयः न स्त्रीविषयः अस्त्रीविषयः तस्मात् स्त्रीविषयः अथवा स्त्रियः विषयः इत्यपि वक्तुं शक्नुमः तदनन्तरं तत्र स्त्रियः विषयः स्त्रीविषयः न स्त्रीविषयः अस्त्रीविषयः तस्मात् तर्हि प्रकृते षष्ठी तत्पुरुषगर्भनै तत्पुरुषसमासः वर्तते इति अवगन्तव्यम् अयोपधात् इत्यस्ति अग्रे नयोपधः अयोपधः तस्मात् अयोपधात् इति तत्र विग्रहः उच्यते आदौ तु यः य उपधा नैव यः उपधा यस्य सः योपधः यः नाम यकारः व्यञ्जनभूतः अत्र विवक्षितः न अयोपधः अयोपधः तस्मात् तर्हि अत्र बहुव्रीहि गर्भनै तत्पुरुषसमासः वर्तते अस्मिन् पदे समीचीनं तत्र
प्रकृतसूत्रं प्रति अन्यतो ङीष् इत्यतः ङीष् इत्यनुवर्तते। स्त्रियां प्रातिपदिकात् प्रत्ययः परश्च इति एते अधिकाराः अत्र लभ्यन्ते। अजाद्यतष्टाप् इत्येतस्मात् अतः इति चापि अत्र अनुवर्तते। समीचीनं। ततः अग्रे सूत्रं नैव व्याख्याता किमुच्यते इति पश्यामः। अथ कार्यासम्भवात् शब्दे कार्यं विज्ञायते विज्ञायते इत्याह। कार्यासम्भवात् कार्यस्य असम्भवात् शब्दे कार्यं विज्ञायते नाम शब्दः यः वर्तते तत्र कार्यं विज्ञायते इत्याह। नाम अतः कथयति किं जातिवाचि यत् न स्त्रियाम् इति तत्र उक्तं खलु। जातेः अस्त्रीविषयात् इत्युक्तं खलु। तर्हि जातेः इत्यतः जातिवाचकः इति अर्थः कुतः आगतः अथवा जातिवाचि इति अर्थः नपुंसकलिङ्गे कुतः स्वीकृतः? जातिशब्दादेव। तदेव अतः एव उक्तवान् अर्थे कार्यासम्भवात् नाम अर्थे कार्यस्य सम्भवः न भवति। शब्दे कार्यं विज्ञायते नाम शब्दः यः वर्तते तत्र कार्यं विज्ञायते। अतः जाति इति यः शब्दः वर्तते तस्मात् जातिवाचकात् शब्दात् इति अर्थः अत्र लभ्यते। एतादृशी तस्य शब्दस्य योग्यता वर्तते। कार्यं तु अत्र कर्तव्यं वर्तते नाम तदेव स्त्रियां ङीष् इत्यादि विधानं कर्तव्यं वर्तते इति विवक्षितं स्यात् ग्रन्थकारेण इति मया किञ्चित् यत्तं विशेषस्तु अत्र द्रष्टव्यः। का विवक्षा अस्य स्यात् इति अग्रे मूले व्याख्यायां कदाचित् वदेत्। भवतु। जातिवाची इति न च स्त्रियां नियतम् इति। तत्र सूत्रार्थः एकवारं द्रष्टव्यः। किमुक्तं? जातिवाची यन्न स्त्रियाम् एतदेवमपि वक्तुं शक्नुमः। जातिवाचकं यत् न स्त्रियां यत् स्त्रियां न भवति तादृशं जातिवाचकं शब्दस्वरूपम् अथवा तादृशः जातिवाचकः शब्दः न स्त्रियां यन्न च स्त्रियाम् अग्रे उक्तं नियतम् अयोपधं न च स्त्रियां नियतम् एवं स्त्रियाम् इत्यनेन सह सम्बन्धः वर्तते नियतम् इत्यस्य नाम नित्यस्त्रीलिङ्गः सः शब्दः न स्यात् इति भावः। न च स्त्रियां नियतं नाम नित्यस्त्रीलिङ्गः सः शब्दः नापेक्षितः जातिवाचकस्तु अपेक्षितः। ततः स्त्रियां ङीष् स्यात् इति एतादृशात् शब्दात् ङीष् इति प्रत्ययः भवति। तर्हि जातिवाचकः अपेक्षितः परन्तु नित्यस्त्रीलिङ्गे न स्यात्। सः शब्दः लिङ्गान्तरे अपि प्रयुज्यमानः स्यात् अथवा लिङ्गान्तरे अपि तस्य प्रयोगः स्यात्। एवं खलु। इति एतादृशात् शब्दात् तत्र स्त्रीत्वविवक्षायां ङीष् इति प्रत्ययः भवति इति भावः। पूर्वं तत्र प्रकरणानुरोधेन आवश्यकतानुसारेण च व्याख्यादिषु वा अस्य सूत्रस्य अस्माभिः श्रवणं कृतं। जातिलक्षणः ङीष् इति एतादृशं यद्वाक्यम् उक्तं तत्र इदमेव सूत्रं विवक्षितं भवति स्म। जातिलक्षणः ङीष् नाम जातेरस्त्रीविषयादयोपधात् इत्यनेन विधीयमानः ङीष् इति भावः। सम्यक् व्याख्याता कथयति स्त्रीविषयः एवं खलु कथयति नियमेन वाच्या यस्याः नाम स्त्रीविषयः अथवा स्त्रीनियमेन वाच्या यस्याः इति बहुव्रीहिणा स्त्रीविषयशब्दः नित्यस्त्रीलिङ्गपरः। स्त्रीविषयशब्दः नियतस्त्रीलिङ्गपरः इति। तर्हि तत्र स्त्रीवाच्या यस्याः इत्युच्यते खलु।
इति बहुव्रीहिणा स्त्रीविषयशब्दः नित्यस्त्रीलिङ्गपरः नाम स्त्रीविषय इति शब्दः यः वर्तते सः नित्यस्त्रीलिङ्गपरः नाम स्त्रीलिङ्गे एव भवति सः शब्दः इति खलु। पश्यामः अग्रे किं कथयितुम् इच्छति। तथा च स्त्रीविषयात् इत्यनेन अनियतलिङ्गादिति विवक्षितं नाम स्त्रीविषयात् इत्यनेन सूत्रेण अनियतलिङ्गात् इति विवक्षितं वर्तते। कथम् एषा विवक्षा प्रतिपाद्यते पुनः एकवारं पठनीयं। नाम तत्र मूले अर्थः कृतः खलु न च स्त्रियान् नियतम् इति अर्थः कृतः अस्ति। तस्य अर्थस्य विश्लेषणं तत्र उक्तं खलु स्त्रीविषयात् इति मूले अस्त्रीविषयात् इत्युक्तं खलु। अतः स्त्रीविषयः नियमेन वाच्या यस्य स्त्रीविषयः नियमेन वाच्या यस्याः इति कथयति एषः यस्याः इति बहुव्रीहिणा स्त्रीविषयशब्दः नित्यस्त्रीलिङ्गपरः नियतस्त्रीलिङ्गपरः नाम स्त्रीविषयशब्दः यः वर्तते नियतस्त्रीलिङ्गपरः स्त्रीविषय इति शब्दविषये न उच्यते परन्तु स्त्रीविषयः अस्ति यस्य शब्दस्य तादृशः सः शब्दः यः नित्यस्त्रीलिङ्गे भवति एवं खलु अग्रे कथयति। तथा च अस्त्रीविषयात् इत्यनेन अनियतस्त्रीलिङ्गादिति विवक्षितं नाम तादृशः शब्दः यः नित्यतया स्त्रीलिङ्गे न भवति। कथयति नैयत्यलाभायैव विषयग्रहणम् इति। तत्र विषयग्रहणम् एतदर्थमेव नाम नित्यतायाः लाभः प्राप्तिः यथा स्यात् तत्र निषेधः च उक्तः नाम नित्यस्त्रीलिङ्गः यः शब्दः नास्ति इति विवक्षितं वर्तते। एतादृशनैयत्य अर्थस्फोरणाय अर्थप्रकटनाय तत्र विषयग्रहणं मूले कृतं वर्तते इति भावः सूत्रे इति भावः। कथयति अन्यथा अस्त्रियाः इत्येव अवक्ष्यत् इति नाम स्त्रीविषयात् इति कथनापेक्षया अस्त्रियादयोपधात् अस्त्रिया अयोपधात् अस्त्रियाः अयोपधात् खलु जातेरस्त्रीविषयादयो इति उक्तं खलु विषयात् इत्युक्तं खलु अन्यथा अस्त्रियाः इत्येव कथयति स्म। अतः नैयत्यलाभः नाम नित्यार्थस्य प्राप्त्यर्थमेव तत्र विषयग्रहणं कृतं वर्तते। नाम नित्यस्त्रीलिङ्गे यः शब्दः वर्तते सः नापेक्षितः अत्र कथयति अन्यथा अस्त्रियाः इत्येव अवक्ष्यते। अस्तु इदानीं पुनः अत्र कश्चन पक्षः उपस्थाप्यमानः वर्तते तस्य निरासः च करिष्यते। तदनन्तरं उदाहरणानाम् अवगमनादपि पूर्वम् अथवा उदाहरणानाम् उपस्थापनादपि पूर्वं प्रकृते तत्र सूत्रगताः केचन विचाराः सैद्धान्तिकाः विचाराः उच्यमानाः वर्तन्ते। तत्र सूत्रे या जातिः उक्ता वर्तते तया जात्या अत्र किं ग्राह्यम् इति च अत्र उच्यमानं वर्तते। नाम जातिः नाम का किमत्र पारिभाषिकरूपेण विशिष्य काचित् जातिः कल्प्यते वा अथवा भिन्नः एव तत्र कश्चन अर्थः अस्माभिः तत्र ग्राह्यो वा इति एतत् अग्रिमसूत्रं यद् वर्तते एतस्य सूत्रस्य पठनेन विषयः स्पष्टीभविष्यति। अस्तु इदानीं तत्र आदौ अत्र कः पक्षः उपस्थाप्यमानः वर्तते तत्पूर्वं शृणुमः। तत्र कथयति ननु यदि नित्यम् एकम् अनेकानुगतं सामान्यम् इति जातिलक्षणम् उच्यते। जातिविषये एव चर्चा इदानीम् आरब्धा वर्तते। उच्यते नित्यम् एकम् अनेकानुगतं सामान्यं नाम यत् नित्यं वर्तते एकमेव भवति एकं सत् अनेकस्मिन् तिष्ठति द्वौ वा त्रयः वा न भवतः इति जातिः इति तार्किकाः नाम नैयायिकाः कथयन्ति तदेव कथयति इति तार्किकोक्ता जातिः इति एवं खलु।
ततः कथयति तर्हि शुक्लादिगुणस्य नित्यत्व एकत्वपक्षे नाम यदि एवं नैयायिकैः जातिलक्षणं यदुच्यते तदेव जातिलक्षणं पुरस्कृत्य यदि अत्रापि तथैव जातिः इति कथयामः यदि तर्हि कथयति शुक्लादिगुणस्य नित्य एकत्वपक्षे नाम शुक्लादिगुणः ये वर्तन्ते तेषां नित्यतया एकत्वं यदि उच्यते शुक्लेत्यादौ अतिव्याप्तिः तर्हि शुक्लशब्दादपि स्त्रीत्वविवक्षायां ङीषि सति शुक्ली इति स्यात् इति अतिव्याप्तिः नाम अतिप्रसङ्गः जायते अतिव्याप्तिदोषः जायते यदि नित्यम् एकानुगतं सामान्यम् इति जातेः लक्षणं यदि कथयेम तर्हि शुक्ल इति शब्दस्य गुणवाचकस्यापि जातित्वे सति तत्र नित्य एकत्वपक्षे शुक्लादि नाम शुक्लेत्यादौ अतिव्याप्तिः नाम अत्रापि लक्षणस्य व्याप्तिः भविष्यति एषा व्याप्तिः च अतिव्याप्तिः भविष्यति अनिष्टानरूपाणां च सम्प्राप्तिः भविष्यति इति भावः कथयति औपगवी कण्ठी इत्यादौ अव्याप्तिश्च इदं नित्यम् एकम् अनेकानुगतं सामान्यमिति तार्किकैः उक्तः यः जातिलक्षणः सः यदि स्वीक्रियते तर्हि औपगवी कठी इत्यादिषु अव्याप्तिः जायते लक्षणं न सङ्गच्छते अत्रापि तत्र जाति यदि एवं यदि अवगम्येत तर्हि प्रकृते अव्याप्तिः जायमाना अस्ति खलु वा न वा यदि नित्यम् एकम् अनेकानुगतं सामान्यम् इति यदि कथयामः तर्हि अग्रे व्याख्याता कथयति सवर्णेभ्यः सवर्णास्तु जायन्ते हि सजातयः इति सजातयः काः भवन्ति सवर्णेभ्यः सवर्णासु जायन्ते नाम सवर्णेभ्यः पुरुषेभ्यः सवर्णासु स्त्रीषु याः जायन्ते ताः तत्र सजातयः इत्युच्यन्ते कथयति इत्यादि स्मृत्या जननेन यत् प्राप्यते एवं खलु जननक्रियया यत् प्राप्यते ब्राह्मणत्वादि सा जातिः चेत् उत्पत्तादौ अव्याप्तिः इति नाम एवं रीत्या इति नाम सवर्णेभ्यः सवर्णासु जायन्ते सजातयः इति स्मृत्याः आश्रयणेन जनेन यत् प्राप्यते नाम तद् आनुवांशिकरीत्या जननेन यद् ब्राह्मणत्वादि प्राप्यते ब्राह्मणत्वादि सा जातिः चेत् एवं खलु सा जातिः चेत् तत्र अग्रे उक्तं युवत्वादौ अव्याप्तिः नाम युव इत्यादिषु शब्देषु युवन् इत्यादिषु शब्देषु अव्याप्तिः भवति नाम लक्षणस्य प्राप्तिरेव न भवति इति कथयति तथा च युवतीतरा इत्यत्र युवतीतरा इति कश्चन प्रयोगः जातेश्च इति पुंवत्वनिषेधः न स्यात् खलु जातेश्च इत्यनेन पुंवत्वस्य निषेधः उच्यते युवती तथैव तिष्ठति एवं खलु इति चेत् न वक्तव्यम् इति चेत् तथा न नाम यदि नित्यम् एकवचनम् अनेकानुगतं सामान्यम् एवं रीत्या जातिः इत्याद्येवं रीत्या जातिलक्षणं यदि सर्वत्र अङ्गीक्रियमाणं वर्तते तर्हि एते उक्ताः ये सन्ति दोषाः ते दोषाः अत्र उपस्थिताः भवन्ति इति भावः तर्हि किं कर्तव्यं निर्दुष्टम् अस्मच्छास्त्रयोग्यं जातिलक्षणं किञ्चन कर्तव्यं येन सर्वापि मर्यादा तत्र रक्षिता भवतु इष्टानि रूपाणि लब्धानि भवेयुः शास्त्रस्य तत्र नाम अवगमनम् अथवा शास्त्रस्य अत्र यानि उदाहरणानि आदाय प्रवृत्तिः जाता वर्तते तस्य सार्थक्यं भवतु अतः तदर्थं वयम् अत्र जातिलक्षणं विस्तरेण पठिष्यामः तच्च अग्रिमे पाठे पठिष्यते अद्यतनपाठः तावत् अत्रैव अस्माभिः अधुना उपसंह्रियते अत्र मङ्गलं कुर्मः।
तत्र मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तत्र स्त्रीप्रत्ययप्रकरणस्य अस्य अस्माकं क्रमे त्रयस्त्रिंशः एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।